ॐ श्रीगणेशाय नमः। अथ श्रीदशमहाविद्यास्तोत्रम्। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो। श्रुतं ज्ञानं महादेव नानातन्त्रतवानतत्। इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो। कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं। मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षैधायकं। श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वरा। श्रीशिवोवाच दुर्लभं तारिणीमार्गं दुर्लभं तारिणीपदं। मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं स्वसाधनं। शमशानसाधनं योनि साधनं ब्रह्मसाधनं। क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं। तव प्रसादात् देवेशि सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनि। नमस्ते कालिके काल महाभयविनाशिनि। शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्री जगत्पालनकारिणी। जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनी। करालां विकटां घोरां मुण्डमाला विभूषितां। हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां। हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरं गणैर्युतां। मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां। नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम्। आद्यामाद्यगुरुराद्याम् आद्यनाथप्रपूजितां। श्रीं दुर्गाधनदामन्न पूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बालां वलागलभूषितां। शिवदूतीं शिवाराध्यां शिवज्ञेयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुं हरप्रियां। सर्वसिद्धिप्रदां नित्यां गुणविवर्जितां। सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं। महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं सम्भासुरमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजमर्दिनीं। भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां
त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहासां प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां साराञ्च मन्त्रसिद्धये इत्येवञ्च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्यां मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठादिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठादि तन्त्रसिद्धिर्नुत्तमा जागर्ति सततं चण्डी स्तवपाठात् भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा वगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धिविद्या प्रकीर्तिता श्रीजगदम्बार्पणमस्तु। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणी जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनी करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवरणालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरुराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गाधनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां वलागलभूषितां शिवदूतीं शिवाराध्यां शिवज्ञेयां सनातनीं सुन्दरीं तारिणीं सर्वशिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणविवर्जितां सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां
विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरी महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं सम्भासुरमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनीं कुजवारे चतुर्दश्यां मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठादिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठादि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठात् भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा वगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धिविद्या प्रकीर्तिता श्रीजगदम्बार्पणमस्तु। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणी जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरुराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गाधनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां
वलागलभूषितां शिवदूतीं शिवाराध्यां शिवज्ञेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणविवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं सम्भासुरमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासां प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनीं कुजवारे चतुर्दश्यां मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठादिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठादि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठात् भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा वगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धिविद्या प्रकीर्तिता श्रीजगदम्बार्पणमस्तु। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणी जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनी करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं
सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरुराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गाधनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां वलागलभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणविवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं सम्भासुरमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनीं कुजवारे चतुर्दश्यां मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठादिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठादि तन्त्रसिद्धिर्नुत्तमा जागर्ति सततं चण्डी स्तवपाठात् भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा वगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धिविद्या प्रकीर्तिता श्रीजगदम्बार्पणमस्तु। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणी जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनी करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि
सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरुराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गाधनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां वलागलभूषितां शिवदूतीं शिवाराध्यां शिवज्ञेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणविवर्जितां सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं सम्भासुरमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्यां मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठादिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठादि तन्त्रसिद्धिर्नुत्तमा जागर्ति सततं चण्डी स्तवपाठात् भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा वगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धिविद्या प्रकीर्तिता श्रीजगदम्बार्पणमस्तु। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणी जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनी करालां विकटां घोरां
मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरुराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गाधनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां वलागलभूषितां शिवदूतीं शिवाराध्यां शिवज्ञेयां सनातनीं सुन्दरीं तारिणीं सर्वशिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणविवर्जितां सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं सम्भासुरमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्यां मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठादिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठादि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठात् भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा वगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धिविद्या प्रकीर्तिता। श्रीजगदम्बार्पणमस्तु। ॐ
नमस्ते चंडिके चंडी चंडमुंडविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणी जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनी करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवरणालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरुराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गाधनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां वलागलभूषितां शिवदूतीं शिवाराध्यां शिवज्ञेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणविवर्जितां सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं सम्भासुरमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनीं कुजवारे चतुर्दश्यां मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठादिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठादि तन्त्रसिद्धिर्नुत्तमा जागर्ति सततं चण्डी
स्तव पाठार्भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा वगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धिविद्या प्रकीर्तिता। श्रीजगदम्बार्पणमस्तु। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणी जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनी करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवरणालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरुराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गाधनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां वलागलभूषितां शिवदूतीं शिवाराध्यां शिवज्ञेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणविवर्जितां सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं सम्भासुरमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनीं
कुजवारे चतुर्दश्यां मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठादिशङ्करी। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठादि तन्त्रसिद्धिर्नुत्तमा। जागर्ति सततं चण्डी स्तवपाठात् भुजङ्गिनी। काली तारा महाविद्या षोडशी भुवनेश्वरी। भैरवी छिन्नमस्ता च विद्या धूमवती तथा। वगला सिद्धविद्या च मातङ्गी कमलात्मिका। एतादश महाविद्याः सिद्धिविद्या प्रकीर्तिता। श्रीजगदम्बार्पणमस्तु। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे। प्रणमामि जगद्धात्री जगत्पालनकारिणी। जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनी। करालां विकटां घोरां मुण्डमाला विभूषितां। हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां। हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्धविद्याधरङ्गणैर्युतां। मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां। नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम्। आद्यामाद्यगुरुराद्याम् आद्यनाथप्रपूजितां। श्रीं दुर्गाधनदामन्न पूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बालां वलागलभूषितां। शिवदूतीं शिवाराध्यां शिवज्ञेयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्यां गुणविवर्जितां। सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं। महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं सम्भासुरमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजमर्दिनीं। भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासां प्रियां धूम्रविनाशिनीं। कमलां छिन्नभालां च
मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनीं कुजवारे चतुर्दश्यां मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठादिशङ्करी चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठादि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठात् भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा वगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धिविद्या प्रकीर्तिता। श्रीजगदम्बार्पणमस्तु। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणी जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनी करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवरणालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरुराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गाधनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां वलागलभूषितां शिवदूतीं शिवाराध्यां शिवज्ञेयां सनातनीं सुन्दरीं तारिणीं सर्वशिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यां गुणविवर्जितां सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं सम्भासुरमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजमर्दिनीं
भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्यां मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठादिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठादि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तवपाठात् भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा वगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धिविद्या प्रकीर्तिता श्रीजगदम्बार्पणमस्तु। ॐ नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणी जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनी करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरुराद्याम् आद्यनाथप्रपूजितां श्रीं दुर्गाधनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालां वलागलभूषितां शिवदूतीं शिवाराध्यां शिवज्ञेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां
सर्वसिद्धिप्रदां नित्यां गुणविवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं सम्भासुरमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी कुजवारे चतुर्दश्यां मायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठादिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठादि तन्त्रसिद्धिर्नुत्तमा जागर्ति सततं चण्डी स्तवपाठात् भुजङ्गिनी काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा वगला सिद्धविद्या च मातङ्गी कमलात्मिका एतादश महाविद्याः सिद्धिविद्या प्रकीर्तिता श्रीजगदम्बार्पणमस्तु।